श्रीगणेशाय नमः। श्रीगणेशस्तोत्रम्। ब्रह्मभूतो नरो योगी गणेशमभजत् सदा। नवधा भक्तिभावेन तत्परस्य महर्षयः। योगाकारेण विघ्नेश एकानेकादिसंश्रितः। भुक्ते स विविधान् भोगान् शुभाशुभसमाश्रितान्। नाहं नरः स्वयं साक्षात् क्रीडति गणनायकः। स्वामी सेवक भावेन ब्रह्मणि शोभते रतः। अनेन विधिना विप्रा भजन्ते गणनायकम्। योगिनः सुखमुख्याश्च मुद्गलाद्या महर्षयः। एतत् सर्वं समाख्यातं गुह्यं गणपतेर्मया। हृदयं तेन विघ्नेशं तोषयध्वं महर्षयः। यथा देहेन्द्रियाध्येषु मुख्यं स्वहृदयं स्मृतम्। यत्र जीवस्वरूपेण तिष्ठति गणनायकः। तथा गणपतेरेतत् हृदयं परिकीर्तितम्। अत्र योगपतिः साक्षात् तिष्ठति ब्रह्मनायकः। अनेन गणनाथं तु यस्तोष्यति नरोत्तमः। स भुक्त्वा सकलान् भोगान् नन्ते योगमयो भवेत्। एवं मदीयवाक्यं ते श्रुत्वा ब्रह्मसुतः परम्। प्रणम्य मां ययुः सर्वे शनकाद्यास्तपोवनम्। एकाक्षरमन्त्रस्य पञ्चकं सेव्य योगिनः। गणेशहृदयं ज्ञात्वा गणपत्या बभूविरे। ततो नित्यं गणेशस्य हृदयं ते महर्षयः। जपन्ति भक्तिसंयुक्ता भ्रमन्ति स्वेच्छयैरितः। अतस्त्वमपि भावेन गणेशहृदयं परम् सेवस्व। गणपत्येषु मुख्यस्तथा भविष्यसि। मुद्गल उवाच एवमुक्त्वा महानागं शेषाय प्रददो शिवः। मन्त्रमेकाक्षरसङ्गं स ययो तं प्रणम्य च। साधयित्वा यथा न्यायं हृदयज्ञो बभूवः। नित्यं हृदयकेनैव तुष्टावद्विरदाननम्। गणेशहृदयं पुण्यं शृणुयाच्छ्रावयेन्नरः। ईशिप्तं प्राप्नुयाच्चान्ते ब्रह्मभूतो भवेदिह।
नित्यं पठेन्नरश्चेदं हृदयं गणपस्य यः स गणेशो न सन्देहो दर्शनसिद्धिदो भवेत्। पुत्रपौत्रकलत्रादि लभते पाठतो नरः धनं सुविपुलं धान्यमारोग्यमचलां श्रियम्। एकविंशतिवारं यो दिवसानेकविंशतिं पठेत् गणपतिं चिन्त्यं स लभेदीप्सितं फलम्। असाध्यं साधयेन्मर्त्यो गणेश हृदयेऽन्यथा राजबद्धं त्रिकालेषु मोचयेत् पाठतो विधे। ब्रह्मभूतो नरो योगी गणेशमभजत् सदा नवधा भक्तिभावेन तत्परस्य महर्षयः। योगाकारेण विघ्नेश एकानेकादिसंश्रितः भुक्ते स विविधान् भोगान् शुभाशुभसमाश्रितान्। नाहं नरः स्वयं साक्षात् क्रीडति गणनायकः स्वामी सेवकभावेन ब्रह्मणि शोभते रतः। अनेन विधिना विप्रा भजन्ते गणनायकम् योगिनः सुखमुख्याश्च मुद्गलाद्या महर्षयः। एतत् सर्वं समाख्यातं गुह्यं गणपतेर्मया हृदयं तेन विघ्नेशं तोषयध्वं महर्षयः। यथा देहेन्द्रियाध्येषु मुख्यं स्वहृदयं स्मृतम् यत्र जीवस्वरूपेण तिष्ठति गणनायकः तथा गणपतेरेतत् हृदयं परिकीर्तितम्। अत्र योगपतिः साक्षात् तिष्ठति ब्रह्मनायकः। अनेन गणनाथं तु यस्तोष्यति नरोत्तमः स भुक्त्वा सकलान् भोगान् नन्ते योगमयो भवेत्। एवं मदीयवाक्यं ते श्रुत्वा ब्रह्मसुतः परम् प्रणम्य मां ययुः सर्वे शनकाद्यास्तपोवनम्। एकाक्षरमन्त्रस्य पञ्चकं सेव्य योगिनः गणेशहृदयं ज्ञात्वा गणपत्या बभूविरे। ततो नित्यं गणेशस्य हृदयं ते महर्षयः जपन्ति भक्तिसंयुक्ता भ्रमन्ति स्वेच्छयैरितः। अतस्त्वमपि भावेन गणेशहृदयं परम् सेवस्व गणपत्येषु
मुख्यस्तथा भविष्यसि। मुद्गल उवाच एवमुक्त्वा महानागम् शेषाय प्रददो शिवः मन्त्रमेकाक्षरसाङ्गम् शययो तं प्रणम्य च साधयित्वा यथा न्यायम् हृदयज्ञो बभूवः। नित्यं हृदयकेनैव तुष्टावद्विरदाननम् गणेशहृदयं पुण्यम् शृणुयाच्छ्रावयेन्नरः ईशिप्तं प्राप्नुयाच्चान्ते ब्रह्मभूतो भवेदिह। नित्यं पठेन्नरश्चेदं हृदयं गणपस्य यः स गणेशो न सन्देहो दर्शनसिद्धिदो भवेत्। पुत्रपौत्रकलत्रादि लभते पाठतो नरः धनं सुविपुलं धान्यमारोग्यमचलां श्रियम्। एकविंशतिवारं यो दिवसानेकविंशतिम् पठेत् गणपतिं चिन्त्यम् सलभे दीप्सितं फलम्। असाध्यं साधयेन्मर्त्यो गणेश हृदयेऽन्यथा राजबद्धं त्रिकालेषु मोचयेत् पाठतो विधे। ब्रह्मभूतो नरो योगी गणेशमभजत् सदा नवधा भक्तिभावेन तत्परस्य महर्षयः। योगाकारेण विघ्नेश एकानेकादिसंश्रितः भुक्ते स विविधान् भोगान् शुभाशुभसमाश्रितान्। नाहं नरः स्वयं साक्षात् क्रीडति गणनायकः स्वामी सेवकभावेन ब्रह्मणि शोभते रतः। अनेन विधिना विप्रा भजन्ते गणनायकम् योगिनः सुखमुख्याश्च मुद्गलाद्या महर्षयः। एतत् सर्वं समाख्यातम् गुह्यं गणपतेर्मया हृदयं तेन विघ्नेशं तोषयध्वं महर्षयः। यथा देहेन्द्रियाध्येषु मुख्यं स्वहृदयं स्मृतम् यत्र जीवस्वरूपेण तिष्ठति गणनायकः तथा गणपतेरेतत् हृदयं परिकीर्तितम्। अत्र योगपतिः साक्षात् तिष्ठति ब्रह्मनायकः। अनेन गणनाथं तु यस्तोष्यति नरोत्तमः स भुक्त्वा सकलान् भोगान् नन्ते योगमयो भवेत्। एवं मदीयवाक्यं ते
श्रुत्वा ब्रह्मसुतः परम् प्रणम्य मां ययुः सर्वे शनकाद्यास्तपोवनम् एकाक्षरमन्त्रस्य पञ्चकं सेव्ययोगिनः गणेशहृदयं ज्ञात्वा गणपत्या बभूविरे ततो नित्यं गणेशस्य हृदयं ते महर्षयः जपन्ति भक्तिसंयुक्ता भ्रमन्ति स्वेच्छयैरितः अतस्त्वमपि भावेन गणेशहृदयं परम् सेवस्व गणपत्येषु मुख्यस्तथा भविष्यसि। मुद्गल उवाच एवमुक्त्वा महानागम् शेषाय प्रददो शिवः मन्त्रमेकाक्षरसाङ्गम् स ययो तं प्रणम्य च साधयित्वा यथा न्यायम् हृदयज्ञो बभूवः नित्यं हृदयकेनैव तुष्टावद्विरदाननम् गणेशहृदयं पुण्यं शृणुयाच्छ्रावयेन्नरः ईशिप्तं प्राप्नुयाच्चान्ते ब्रह्मभूतो भवेदिह नित्यं पठेन्नरश्चेदं हृदयं गणपस्य यः स गणेशो न सन्देहो दर्शनसिद्धिदो भवेत् पुत्रपौत्रकलत्रादि लभते पाठतो नरः धनं सुविपुलं धान्यमारोग्यमचलां श्रियम् एकविंशतिवारं यो दिवसानेकविंशतिम् पठेत् गणपतिं चिन्त्यम् सलभे दीप्सितं फलम् असाध्यं साधयेन्मर्त्यो गणेशहृदयेन्यता राजबद्धं त्रिकालेषु मोचयेत् पाठतो विधे ब्रह्मभूतो नरो योगी गणेशमभजत् सदा नवधा भक्तिभावेन तत्परस्य महर्षयः योगाकारेण विघ्नेश एकानेकादिसंश्रितः भुक्ते स विविधान् भोगान् शुभाशुभसमाश्रितान् नाहं नरः स्वयं साक्षात् क्रीडति गणनायकः स्वामी सेवकभावेन ब्रह्मणि शोभते रतः अनेन विधिना विप्रा भजन्ते गणनायकम् योगिनः सुखमुख्याश्च मुद्गलाद्या महर्षयः एतत् सर्वं समाख्यातं गुह्यं गणपतेर्मया हृदयं तेन विघ्नेशं तोषयध्वं महर्षयः
यथा देहेन्द्रियाध्येषु मुख्यं स्वहृदयं स्मृतम् यत्र जीवस्वरूपेण तिष्ठति गणनायकः तथा गणपतेरेतत् हृदयं परिकीर्तितम् अत्र योगपतिः साक्षात् तिष्ठति ब्रह्मनायकः अनेन गणनाथं तु यस्तोष्यति नरोत्तमः स भुक्त्वा सकलान् भोगान् नन्ते योगमयो भवेत् एवं मदीयवाक्यं ते श्रुत्वा ब्रह्मसुतः परम् प्रणम्य मां ययुः सर्वे शनकाद्यास्तपोवनम् एकाक्षरमन्त्रस्य पञ्चकं सेव्ययोगिनः गणेशहृदयं ज्ञात्वा गणपत्या बभूविरे ततो नित्यं गणेशस्य हृदयं ते महर्षयः जपन्ति भक्तिसंयुक्ता भ्रमन्ति स्वेच्छयैरितः अतस्त्वमपि भावेन गणेशहृदयं परम् सेवस्व गणपत्येषु मुख्यस्तथा भविष्यसि मुद्गल उवाच एवमुक्त्वा महानागम् शेषाय प्रददो शिवः मन्त्रमेकाक्षरसाङ्गम् स ययो तं प्रणम्य च साधयित्वा यथा न्यायम् हृदयज्ञो बभूवः नित्यं हृदयकेनैव तुष्टावद्विरदाननम् गणेशहृदयं पुण्यम् शृणुयाच्छ्रावयेन्नरः ईशिप्तं प्राप्नुयाच्चान्ते ब्रह्मभूतो भवेदिह नित्यं पठेन्नरश्चेदं हृदयं गणपस्य यः स गणेशो न सन्देहो दर्शनसिद्धिदो भवेत् पुत्रपौत्रकलत्रादि लभते पाठतो नरः धनं सुविपुलं धान्यमारोग्यमचलां श्रियम् एकविंशतिवारं यो दिवसानेकविंशतिं पठेत् गणपतिं चिन्त्यम् सलभे दीप्सितं फलम् असाध्यं साधयेन्मर्त्यो गणेशहृदयेन्यता राजबद्धं त्रिकालेषु मोचयेत् पाठतो विधे ब्रह्मभूतो नरो योगी गणेशमभजत् सदा नवधा भक्तिभावेन तत्परस्य महर्षयः योगाकारेण विघ्नेश एकानेकादिसंश्रितः
भुक्ते सविविधान् भोगान् शुभाशुभसमाश्रितान् नाहं नरः स्वयं साक्षात् क्रीडति गणनायकः स्वामी सेवकभावेन ब्रह्मणि शोभते रतः अनेन विधिना विप्रा भजन्ते गणनायकम् योगिनः सुखमुख्याश्च मुद्गलाद्या महर्षयः एतत् सर्वं समाख्यातं गुह्यं गणपतेर्मया हृदयं तेन विघ्नेशं तोषयध्वं महर्षयः यथा देहेन्द्रियाध्येषु मुख्यं स्वहृदयं स्मृतम् यत्र जीवस्वरूपेण तिष्ठति गणनायकः तथा गणपतेरेतत् हृदयं परिकीर्तितम् अत्र योगपतिः साक्षात् तिष्ठति ब्रह्मनायकः अनेन गणनाथं तु यस्तोष्यति नरोत्तमः स भुक्त्वा सकलान् भोगान् नन्ते योगमयो भवेत् एवं मदीयवाक्यं ते श्रुत्वा ब्रह्मसुतः परम् प्रणम्य मां ययुः सर्वे शनकाद्यास्तपोवनम् एकाक्षरमन्त्रस्य पञ्चकं सेव्य योगिनः गणेशहृदयं ज्ञात्वा गणपत्या बभूविरे ततो नित्यं गणेशस्य हृदयं ते महर्षयः जपन्ति भक्तिसंयुक्ता भ्रमन्ति स्वेच्छयैरितः अतस्त्वमपि भावेन गणेशहृदयं परम् सेवस्व गणपत्येषु मुख्यस्तथा भविष्यसि मुद्गल उवाच एवमुक्त्वा महानागम् शेषाय प्रददो शिवः मन्त्रमेकाक्षरसाङ्गम् शययो तं प्रणम्य च साधयित्वा यथा न्यायम् हृदयज्ञो बभूवः नित्यं हृदयकेनैव तुष्टावद्विरदाननम् गणेशहृदयं पुण्यं शृणुयाच्छ्रावयेन्नरः ईशिप्तं प्राप्नुयाच्चान्ते ब्रह्मभूतो भवेदिह नित्यं पठेन्नरश्चेदं हृदयं गणपस्य यः स गणेशो न सन्देहो दर्शनसिद्धिदो भवेत् पुत्रपौत्रकलत्रादि लभते पाठतो नरः धनं सुविपुलं धान्यमारोग्यमचलां श्रियम्
एकविंशतिवारं यो दिवसानेकविंशतिं पठेत् गणपतिं चिन्त्यं सलभे दीप्सितं फलम् असाध्यं साधयेन्मर्त्यो गणेश हृदयेऽन्यथा राजबद्धं त्रिकालेषु मोचयेत् पाठतो विधे श्रीगणेशस्तोत्रम् श्रीगणेशार्पणमस्तु। ॐ श्रीगणेशाय नमः।